पवन कल्याण महोदयस्य अभिनव कृष्णदेवराय इति प्रशस्तिं वयं दातुम् उत्सुकाः। यथा कृष्णदेवरायः विजयनगर मध्ये सर्व सनातन धर्मस्य प्रतिष्ठां कृतवान्, व्यासराज अनुग्रहेण कृष्णदेवरायः यथा आदर्श राज्यं कृतवान् तथा अस्माकम् अभिनव कृष्णदेवराय महोदयः पवन कल्याण महोदयः अस्माकं देशे सनातन धर्म रक्षणार्थं विशेषरूपेण यशस्वी भूयात् इति प्रार्थनां कृत्वा इदानीमेव सः कोटिगीतालेखनयज्ञस्य दीक्षामपि स्वीकृतवान्। सोऽपि भगवद्गीतालेखन यज्ञे पात्रं स्वीकृतवान्। ये भगवद्गीतालेखनयज्ञे पात्रं स्वीकृतवन्तः तेषां मनसः अभीष्टं सर्वदा